ओम भूर्भुवः उपांपति वरुणाय नमः इत्यावाहयन्त्रागच्छ यागच्छ समर्पयामि। देवादि पूजये ओम गणपतये नमः, ओम वरुणाय नमः, विष्णु द्वारपालाय नमः, कुमुदानिधये नमः, मत्स्यन्याय नमः, ओम सन्ततिश्रेभ्यो नमः, मंगदेशाय नमः, ब्रह्मदेशाय नमः, स्वर्गादिभ्यो नमः, चतुर्जुगाय नमः, चतुर्वेदिभ्यो नमः, बृहदिषष्टि सहस्रेभ्यो सिघ्नादिवासदेवताभ्यो नमः, ओम नमः, ओम अर्कादिसप्तवासभ्यो नमः, प्रतिवसुभ्यो नमः, वसुन्धादिभ्यो नमः, वसेतासनाभ्यो नमः, भोजोगिभ्यो नमः, लग्नेभ्यो नमः, करणेभ्यो नमः, ओम अश्विनादि नक्षत्रेभ्यो नमः, ओम प्रभये नमः, ओम रं लक्ष्मण सिंहाय नमः, ओम सं सत्वाय नमः, ओम रं रजसे नमः, ओम तमसे नमः, ओम आत्मने नमः, अंतरात्मने नमः, ओम ग्रहाय नमः, ओम तुलसी नमः, मध्ये प्रधान देवता लक्ष्मण सिंहाय नमः। आकाशे चान्तरिक्षे दशदिश भुवने पुष्पमध्ये कुशाग्रे भस्मे काष्ठेश्च लौहे क्षितिजलपवने स्थावरे जङ्गमे वा दक्षे सर्वसदेनां असुरासुरपुरे सर्वशैले प्रसूते एवं सर्वत्र संस्थिते विराजितमहो पातु मां नरसिंह पुरसलक्ष्मणसिंहाय समर्पयामि। अवाहं संस्थापनासनिध्यासनिरोधन सकलीकरण ओम तस्ते प्राणपशुपते घ्राणप्राणाः पञ्चविंशति तस्मात् यागत्यं सुखं चिरतिष्ठन्तु न स्वाहा। ओम अस्मि प्राणं प्रतिष्ठन्तु, अस्मि प्राणं धरन्तु च, अस्मि दिवतपञ्चाय मामतिश कश्चन मनोर्युति जुष्टामार्ग्यस्य बृहस्पति यज्ञमिमं तनुपरिष्टं यज्ञं समिमं ददातु विश्वेदेवा संयमादेतम प्रतिष्ठं जीर्णधाता बृहस्पतीन्द्रस्य चारु द्रव्याय कलशस्य विष्णु कण्ठनेत्रं समाश्रिता गुणेस्तस्य ब्रह्मादिमन्त्रगुणा स्मृताः उच्चं च हरन्ता सतदीपा वसुन्धरा ऋग्वेदाता चतुर्वेदा अथर्वण अङ्गिरा सहिता समे कलशितो समाश्रिता अत्र गायत्री सावित्री शान्ति वृष्टिकरी तथा आयान्तु देवपूजार्थं दुरितक्षयकारकां देवतानां मध्यमानं मोदधो उत्पन्नसि तथा मम विद्युत्पविष्टं स्वयं विदेव समिद्धान्तिवासवै द्वैष्टिकाः शिवं द्वेषे विष्णुतत्त्व प्रजापति आदित्य सवित्रा विश्वदेवा समितुकाः वै दुष्टन्ति भूतानि सतकामं फलफलं घंटा घंटा Hari tengah itu dia Vishnu कर्तव्यश्री नागस्य गोत्र संभूत श्रीमान कैलास चंद्र। गोत्रः तस्य धर्मपत्न्या नागस्य गोत्रात् सुप्रभा गोत्रे प्रतिनिधित्व स्वरूपे काश्यपानि नाना गोत्र नाना नाम देवत बंगाली पाटा स्थित समस्त भक्तवृन्दान् मनोवांछित काम फलप्राप्त्यार्थे अद्य दिवसे भगवती मा मंगला देवी पूजा कर्मांग समये ब्राह्मणा स्वस्ति भवन्तु ब्रुवन्तु कर्मधिं भवन्तु ब्रुवन्तु च पुण्याः भवन्तु ब्रुवन्तु। ओम स्वस्ति न इंद्रो बृहस्पतिः स्वस्ति न पूषा विश्ववेदाः स्वस्ति न ताभ्यो अरिष्टनेमि स्वस्ति न बृहस्पतिः ददातु। ओम स्वस्ति स्वस्ति स्वस्ति। पुण्यावाचन कृत्वा पुण्यां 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 एवमस्तु विज्ञापयामि गोब्राह्मणं शुभं भवतु राज्ञा प्रदानं शान्तिर्भवतु अस्य वेलायां शुभं भवतु यजमान सर्वाभीष्टसिद्ध्यर्थे अद्य दिवसे भगवती मा मंगला देवी पूजन कर्मांग क्रियते यथा तथा सर्वे नवग्रह एकादश तपोदा शुभं भवतु शुभं भवतु शुभं भवतु। संकल्प प्रणवे पुरितत्वयं प्रमुखं तिलकण्डुलपुष्पाणि तुलसी दलमुखिपे दर्भोदकनुपेतं ताम्रपात्रं सुशुभ्रितं प्रभाविमुखमानिश्च संकल्प विधिना करे। ओम विष्णु विष्णु विष्णु। समस्त भारतवर्ष समस्त तीर्थ गोचिंतागर गंगे यमुनेश्चैव गोदावरी सरस्वती नर्मदे सिंधु कावेरी जलेस्मिन् सन्निधिं कुरु कुरुक्षेत्र गया गंगा प्रभास पुष्कराणि च एतानि पुण्यतीर्थानि भगवती मा मंगला देवी पूजन कर्म संकल्पकाले भवन्ति। टिके पाणी डाला। ओम विष्णु तुलिधर जय विष्णु पुजारे दिदार विष्णु निराकार विष्णु साकार विष्णु तुलिधर पाणी टिके दिया तापर जल टिके दिया। ओम विष्णु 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 शुक्लांबरधरं विष्णु माटी हाथ होगा चतुरस्थ पचपटे विष्णु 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 शुक्लांबरधरं विष्णु शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्न प्रशान्तये स्मृते सकलकल्याण भाजनं यत्र जायते पुरुषोत्तमं नित्यं प्रजानं सर्वगणि शङ्खचक्रगदानि द्वारिकालययुत गोविन्द पुनरिकाख्यं रक्षमां शरणागत। ओम विष्णु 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 अद्य पुण्याहानि।